Gurubhyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Dhruvakrut Bhagavat Stuti. Chanting the Dhruva Stuti, a 12-verse hymn from the Srimad Bhagavatam, grants immense spiritual benefits like divine vitality, control over senses, liberation, wealth, and self-realization by invoking Lord Vishnu's grace, awakening consciousness, removing obstacles, and ensuring one's desires align with the divine, leading to unshakable focus on God. It's believed to grant the power to overcome negativity, achieving inner peace, and attain the highest spiritual goals, making the devotee unshakable in devotion. ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषं शुष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमचष्टविश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविधा कथमात्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्ययविमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं गुणपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि ऋणाम् या निवृत्तिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जनकथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नातमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानां येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमीसमर्त्यं ये चान्वदः श्रुतसुहृद्गृहवित्तदाराः ये त्वब्जनाभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः त्रियङ्नगद्विजसरीसृपदेवदैत्य मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्तविष्टमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः कल्पान्तये तदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसकस्तदङ्के यन्नाभिसिन्धुरुह काञ्चनलोकपद्म गर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्
परिशुद्धविबुद्ध्य आत्मा कूटस्थ आदिपुरुषो भगवांस्त्यधीशः यद्बुद्ध्यवस्थितिमकण्ठितया स्वदृष्ट्या द्रष्टास्तितावदिमको व्यतिरिक्त आसे यस्मिन् विरुद्धगतयो यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्य मानन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्ममासीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान् इति श्रीमद्भागवतमहापुराणे चतुर्थः स्कन्धे नवमोऽध्याये ध्रुवकृतभगवत्स्तुतिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.